श्री ज्योतिर्लिंगा केदारनाथा केदारेश्वरा। ॐ श्री सरस्वती दिनकर रूपाय पठन्ति श्री केदार सहस्रनामस्य। ॐ श्री गणेशाय नमः। ॐ श्री रवलनाथाय नमः। ॐ श्री ज्योतिस्वरूपाय नमः। ॐ वटुरूपाय नमो नमः। कदाचित् संचरन् योगी जामदग्न्यश्रमागतः सत्कृत्स्नेन तं प्राह श्लक्ष्णं मधुराया गिरा। मुनेरवलनाथस्य रत्नाचलनिवासिनः सहस्रनामस्तोत्रं मे कथयस्व सविस्तरे। एवं स योगिना पृष्टो जामदग्न्यरुवाञ्चितं त्वया रवलनाथस्य यत्पृष्टो मङ्गलं प्रदम्। सहस्रनामस्तोत्रं ते शृणुष्व वदतो मम। अस्य श्रीकेदारसहस्रनामस्तोत्रमन्त्रस्य। जामदग्न्यऋषिः अनुष्टुप् छन्दः श्रीरवलनाथ परमात्मा देवता श्रीरवलनाथ प्रसाद सिद्ध्यर्थे जपे विनियोगः। ॐ अथन्यासः। ॐ रन् अङ्गुष्ठाभ्यां नमः। ॐ वं तर्जनीभ्यां नमः। ॐ लं मध्यमाभ्यां नमः। ॐ रन् अनामिकाभ्यां नमः। ॐ वं कनिष्ठिकाभ्यां नमः। ॐ लं करतलकर। ॐ पृष्ठाभ्यां नमो नमः। ॐ एवं हृदयादि। ॐ रं हृदयाय नमः। ॐ वं शिरसे स्वाहा। ॐ लं शिखायै वौषट नमो नमः। ॐ नां कवचाय हुं। ॐ थां नेत्रत्रयाय वौषट। ॐ यं अस्त्राय फट्। ॐ अथ ध्यानं नमो नमः। ध्याय देवं परेशं त्रिगुणगुणमयं ज्योतिरूपं स्वरूपं वामे पात्रं त्रिशूलं डमरुगसहितं खड्गदक्षे विराजम्। शेषारूढं सुरेशं क्रमणपदयुगं भक्तकारुण्यगम्यं सर्वाङ्गे लिङ्गभूषम् उपवितसहितं नाथमार्गाधिपत्यम्। दैत्यघ्नं भक्तपालं सकलमगहरं ज्ञानमानन्दचित्तं सर्वार्थं सर्वरूपम् अगुणसगुणदं श्रीपदं नाथरूपम्। शेषारूढो भवेद्विष्णुस्त्रिशूली शिवरूपधृत् उपविति भवेद् ब्रह्मा खड्गशक्तिसमन्वितः। सर्वदेवमयी मूर्तिः सर्वाराध्यस्वरूपवान् सर्वाचरणमार्गाणां सर्वकर्मफलप्रदः। हेतुभूतशरीरस्थं हेतुसाधनवर्जितम् अहेतुकसदानन्दं श्रीनाथ प्रकृतीश्वरम्। ॐ श्रीनाथो रेणुकानाथो जगन्नाथो जगाश्रयः श्रीगुरुर्गुरुगम्यश्च गुरुरूपो कृपानिधिः। गणेशो गणनाथश्च गणपूज्यो गणाश्रयः पीठेशो पीठरूपस्थो पीठपूज्यो सुखावहः। भैरवो भैरवश्रेष्ठो भैरवायुधधारकः। सिद्धसिद्धिप्रदः साध्यो सिद्धमण्डलपूजितः। बटुरूपो बटुस्वामिन् बटुपालनकारणः। पदरूपः पदप्राप्तः पदेशः पदनायकः। दूतीक्रमो दूतीनाथः शाम्भवः शङ्करप्रभः। वीरो वीरप्रदः शूरो वीरेशो वरदायकः। वीरनाथो वीररूपो वीरायुधधारकः। चतुराश्रमनिष्ठश्च चतुर्मूर्तिश्चतुर्भुजः। षष्ठाशो घटिकारूपः फलसङ्केतवर्धकः। नवनाथो नवाङ्कस्थो नवचक्रेश्वरो विभुः। वीरावली प्रियः शान्तो युद्धविक्रमदर्शकः। पञ्चपञ्चकतत्त्वस्थ तत्त्वातीतः स्वरूपकः। श्रीमन्त श्रीकलानाथः श्रेयदः श्रेयवानिधिः। मालाधरो मुनिश्रेष्ठो मुनिमानसहंसकः। मन्त्रराजो मन्त्ररूपो मन्त्रपुण्यफलप्रदः। गुरुमण्डलरूपस्थो गुरुमण्डलकारणः। तिथिमण्डलरूपश्च वृद्धिक्षयविवर्जितः। तिथिरूपस्थितिरीतस्तिथिरूपविवर्जितः। प्रथम प्रथमाकारो द्वितीये शक्तिसंयुतः। गुणत्रय तृतीयोऽसौ युगरूपचतुर्थकः। पञ्चभूतात्मसाक्षीशो ऋतुषड्गुणभावनः। सप्तधातुस्वरूपश्च अष्टमा सिद्धिसिद्धिदः। नवनाद नवम्यस्थो दशदिक्रूपधारकः। रुद्र एकादशाकारो द्वादशादित्यदीपकः। सर्वसिद्धि त्रयोदशो मनुरूप चतुर्दशः। पूर्णरूप त्रिपञ्चस्थस्त्रिपञ्चातीतमानसः। रकार ब्रह्मरूपश्च वकारो विष्णुरव्ययः। लकारः शिवरूपोऽसौ श्रीनाथ प्रकृतीश्वरः। अकारादिक्षकारान्त वर्णसम्पूर्णमन्त्रगः। व्यञ्जनो व्यञ्जनातीतो विसर्गः स्वरभूषणः। अनन्त अव्ययस्त्वाद्य आदिशक्तिवरप्रदः। आनन्द आद्य संस्थान आद्य कारणलक्षणः। कर्ता कारयिता कार्यः कार्यकारणलक्षणः। कलानाथः कलातीतः काव्यनाटकबोधकः। कालहन्ता कालसाध्यः कालचक्रप्रवर्तकः। कालाभिरुद्रसन्दीप्तः कालान्तकभयङ्करः। खड्गीशः खड्गनाथश्च खड्गशक्तिपरायणः। गर्वघ्नो दैत्यसंहर्ता गमागमविवर्जितः। घनश्यामो घनानन्दो घनधारा प्रवर्तकः। घनकर्ता घनत्राता घनबीजसमृद्धिदः। ओंकारसिद्धिसाध्यश्च वेदवर्णनसाङ्गकः। चत्वारि वर्णरूपश्च चतुराश्रमनिश्चयः। छन्दसारो छन्दकर्ता छन्द अन्वयधारकः छत्रसिंहासनाधीशो भक्तछत्रसमृद्धिमान्। जपो जपप्रियो जाप्यो जपसिद्धिप्रदायकः जपसङ्ख्या जपाकारः सर्वमन्त्रजपप्रियः। झषरूपो धरो देवो झषवृद्धिविवर्जितः यमशासनकर्ता च यमपूज्यो धनाधिपः। टङ्कायुध शिवप्रीतो टङ्कारो लाङ्गलाश्रयः डमरुप्रीतिडामर्यो तन्त्रडामरस्थापकः। ढकारढवलाध्यानः पशुपाशविमोचकः नवार्णजपसुप्रीतस्तन्त्रविग्रहविग्रहः। ठक्कित्तचित्तचित्तस्थो दयारूपो दयाकरः धनदो धननाथश्च धनधान्यप्रदायकः। नररूपो नरश्रेष्ठो नरोत्तम नराधिपः नरसंस्थानकर्ता च नर सर्वत्र व्यापकः। नादो नादप्रियो नाद्यो नादब्रह्माण्डपूरकः नादज्ञानरतो नित्यो नादान्तपददायकः। पलरूपः पलातीतः पल अक्षरलक्षणः पलसङ्ख्याक्षरो वर्ण सङ्ख्यासङ्केतकारकः। फलदो फलदाता च फलकर्ता फलप्रियः फलाश्रयः फलातीतः फलमुक्तिनिरञ्जनः। बलरूपो बलप्रीतो बलाश्रय निराश्रयः बलानन्दो बलग्रामो बलीशो बलनायकः। भविष्यज्ञो भयत्राता भयकर्ता भयारिहा भावनारूपधानस्थो भावार्थफलदायकः। मनस्थो मनमध्यस्थो मनोमायाविवर्जितः मनः सन्तापहर्ता च मनमानसमोहनः। मनः कल्पितकल्पस्थः कल्पनापूरणालयः मनः सङ्कल्पसङ्कल्पो मनः सङ्कल्पपूरकः। मनः स्वच्छन्दकर्ता च छन्दमानसतोषकः मानसो मानसाक्षिस्थो मानसोल्लासकारणः। मानातीत स्वयं मान्यो भक्तमानससंश्रयः मनः कामादिवाचांशो मनोबुद्धिविवर्जितः। यशस्वी यशकर्ता च यशदो यशनायकः यशमार्गो यशप्राप्तो यशमार्गसुदीपकः। रकार अग्निबीजस्थो रवलाख्यानकीर्तनः रत्नाप्रभा रत्नदीप्तो रत्नासुरवधोस्तवः। रतिनाथो रतिप्रीतो रतिलावण्यसुन्दरः रमाप्रियकरो रम्यो रमासाह्यमहोत्सवः। रत्नाचल निवासस्थो रत्नभूषणभूषणः। रत्नेशो रत्नदाता च रत्नविग्रहविग्रहः। लययोगो लयध्येयो लयसाधनसाधनः लयालयजितो लभ्यो लब्धवाञ्छाप्रवर्तकः। वर्धमानो वृद्धरूपो वृद्धभक्तिप्रियोत्तमः वनस्थो वनरूपस्थो वनक्रीडापरायणः। वयातीतो वयतृप्तो वरुणो वरुणालयः वर्षाकालो वर्षरूपो वर्षान्तो वर्षलक्षण। शक्तिरूपः शक्तिदाता सर्वशक्तिपतिप्रभुः शक्तिनाथः शक्तिजितः शक्ति एव उपासकः। षण्मासायं कर्ता च विषुवादिविभावकः ऋतुकर्ता ऋतुप्रीत ऋतुषड्विग्रहाश्रयः। सर्वत्रः सर्वदा पूज्यो सर्वपूजकरक्षकः सर्वसौभाग्यवित्तस्थो नित्यार्चनरताश्रयः। सदाचाररतो नित्यो नित्याश्रयरताश्रयः सर्ववर्णमयो वर्णो वर्णधर्मपरायणः। सर्वज्ञः सर्वगः सर्वजित सर्वनायकः सर्वान्तर सर्वव्यापी सर्वकर्म प्रवर्तकः। सर्वार्थः साधकः साध्यः सिद्धिसाधकसाधकः साधनोपायदाता च साधनाश्रेयदायकः। हयासन समारूढो हयनाथो हयाधिपः हविर्भोक्ता हविप्रीतो हव्यवाहन हव्यकृत्। लकारवर्णभेदस्थो लघुरूप लघुक्रियः स्थूलरूप स्थूलकार्यः स्थूलास्थूलविशालगः। क्षमारूपो दयासिन्धुः क्षमालक्षणदायकः क्षमाकारो क्षमानाथो क्षमापूरितलोचनः। क्षमाचिन्तनप्रीतस्थ क्षमासाधनसाधकः क्षमावन्त अतिप्रीतः क्षमा आचरणोन्मुखः। ओङ्कारमूलमन्त्रस्थो मातृकावर्णसम्भवः मातृकाव्यापितब्रह्म मातृकासिद्धिदायकः। षट्चक्रभेदकर्ता च षट्चक्राश्रयसंश्रयः षट्चक्रमातृकाव्याप्तः षट्चक्रवर्णलक्षणः। मूलाधार निवासश्च गणेशः सिद्धिदायकः स्वाधिष्ठानो ब्रह्मरूपः प्रजासृजनकारणः। मणिरूपो महाविष्णुरिच्छाशक्तिसमन्वितः अनाहतो महादेवो द्रव्यशक्तिसमाहितः। जीवरूप विशुद्धस्थ प्राणशक्तिमुखाश्रयः हंसाब्जो गुरुरूपोऽसौ हंसमन्त्रार्थमन्त्रगः। सहस्रारः सहस्राक्षः शीर्षपादसहस्रवान् सहस्रायुधहस्तस्थो वर्णसाहस्रकर्णिकः। सञ्चिन्मय समाधिस्थो बिन्दुरूप सुखाश्रयः सर्वलक्षणसम्पन्नः सर्वत्रः सर्वतोमुखः। सर्वज्ञः प्रीतिचित्तोऽसौ सर्वज्ञानप्रियोत्तमः सर्वसंस्थानदेवस्थः सर्वशक्तिसमन्वितः। सर्वेश्वरः सर्वकार्यः कार्याकारणनिर्जितः ज्योतिरूपो जगत्साक्षी ज्योतिर्विज्योतिषाश्रयः। ज्योतिर्लिङ्गो ज्योतिमूर्ति ज्योतिकर्ता जगन्मयः लिङ्गचिह्नत सर्वाङ्गो लिङ्गार्चन प्रियोत्तमः। एककालो द्विकालश्च त्रिकालः सर्वकालिकः कालकर्ता कालनेमि कालसङ्ख्याग्निदीपकः। उपासक प्रियोपास्य उपासक प्रियङ्करः महाकालो महारूपो महाशूरो महोत्सवः। महाभागो महावेगो महायोगो महानिधिः महानिर्वाणरूपस्थश्चित्तनिर्वाणदर्शकः। महाबोधो महायोद्धो स्वास्त्रप्रत्यस्त्रवर्षकः महायागहविर्भोक्ता महाकर्म प्रवर्तकः। ब्रह्मज्ञो ब्रह्मरूपश्च ब्रह्मण्यो ब्रह्म उत्तमः ब्रह्मकर्म क्रियासक्तः कर्म ब्रह्म स्वरूपकः। क्षेत्रज्ञ क्षेत्रपालश्च क्षेत्रकीर्तनवर्धकः क्षात्रधर्म प्रवीणश्च ख्यातिकर्ता क्षयातिगः। विश्वरूपो विश्वकर्ता विश्वासफलदायकः मुनिध्येयो मुनित्राता मुनिमानसहंसकः। इच्छाज्ञानक्रियातीत इच्छाज्ञानक्रियाश्रयः वाञ्छाकल्पलतारूपः कल्पनावाञ्छितप्रदः। कल्पवृक्षः कल्पनाथः कल्पनाकारमानसः कल्पकर्ता कल्पसाक्षी महाकल्पप्रवर्तकः। सामगायन सुप्रीतः सामस्वर प्रकाशकः वेदसारो वेदगम्यो वेद वेदाङ्गपारगः। वेदान्तभाष्यरूपस्थो वेदान्तप्रतिपाठकः भाष्यलक्षणवेदान्तः सिद्धान्तः सर्वदर्शकः। शास्त्रार्थशास्त्रकर्ता च शास्त्रमार्गप्रवर्तकः शास्त्रशासनकर्ता च शास्त्राधारो जगन्मयः। आनन्दरूपनित्यस्थ प्रकाशानन्दरूपवान् अखण्डानन्ददातासौ पूर्णानन्दस्वरूपवान्। निराधारो निराकारो निर्मलो निर्मलाश्रयः निर्गुणो निर्मलातीतो निष्कामो निरुपद्रवः। नित्यमुक्तो निर्विकारो निःप्रपञ्चो निराश्रयः नित्यशुद्धो नित्यसाध्यो नित्यानन्दवरप्रदः। निष्कारणो निष्कलङ्को निरुपाधिर्निरीश्वरः निर्मदो मदहन्ता च निश्चिन्तो निरहङ्कृतिः। निर्महो मोहनाशश्च निर्ममो ममताहरः। निष्पापपापनाशश्च निक्रोधः क्रोधनाशकः। निःसंशयः संशयन्धो निर्लोभो लोभनाशकः। निर्भवो भवनाशश्च निर्विकल्पो विकल्पकृत्। निर्भेदो भेदहन्ता च निर्नाशो मृत्युनाशकः। निन्दाद्वेषोऽतीतकर्ता निन्दाद्वेषोपहारकः। गोपालो गोमतीप्रीतो गोधनाधिप ईश्वरः। गोसाक्षी गोप्रवर्तोऽसौ गोरक्षक गुहाश्रयः। ग्रहनक्षत्रतारस्थस्तारका ज्योतिनायकः। तारणाश्रयरूपस्थस्तारणाश्रयदायकः। तारको तारकस्वामिन् तारणो तारणप्रियः। एकतारो द्वितारश्च स्त्रितारो मन्त्रकाश्रयः। एकरूपो एकनाथो बहुरूपस्वरूपवान्। लोकसाक्षी त्रिलोकेश स्त्रिगुणातीतमूर्तिमान्। यज्ञप्रियो यज्ञकर्ता यजमानस्वरूपवान्। यजुर्वेदो यजुः साक्षी यजुर्वेदहविप्रियः। बालतारुण्यरूपस्थो वृद्धरूपप्रदर्शकः। अवस्थात्रयभूतस्थो व्यवस्थात्रयवर्जितः। वाचा चत्वारि निर्माण्यो वाचातीतप्रकाशवान्। वाच्यवाचकभावार्थो वाक्यार्थप्रियमानसः। महावाक्यप्रमाणस्थो महावाक्यप्रबोधकः। अर्थसाक्षी ह्यर्थरूपो ज्योतिरूपप्रकाशवान्। जिताहारो जितक्रोधो जितमानसमानसः। परमाणुः प्रमाणस्थो कोटिब्रह्माण्डनायकः। श्रीकृष्णद्वारकानाथो गोपिकाभोगदायकः। कंसारीपूतनाहन्ता संसारश्रमनाशकः। मुकुन्दो मुक्तिदाता च मुक्तो मुक्तजनाश्रयः। मूचकन्दवरप्राप्तो दैत्यसंहारकारकः। नादासक्तो नादकर्ता वेणुनादनतत्परः। गोपिकामनसंहर्ता गोपबालकनायकः। गोवर्धनधरो गुप्तो भावनागुप्तसंज्ञकः। भावनापूरणश्रेष्ठो भावाभावविवर्जितः। नरनारायणो विष्णुः कार्याकारणरूपवान्। कार्यसाक्षी कार्यरूपी कार्याकार्यप्रवर्तकः। पन्नगः पन्नगाधीशः पन्नगासनविग्रहः। पञ्चाशद्वर्णपीठस्थो पञ्चाक्षरजपप्रियः। स्वरविकृतिकर्ता च स्वरातीतः स्वयं विभुः। स्वर्गतिः स्वगतिर्दाता नियन्ता नियताश्रयः। भूमिरूपो भूमिकर्ता भूधरो भूधराश्रयः। भूतनाथो भूतकर्ता भूतसंहारकारकः। भविष्यज्ञो भयत्राता भवदो भवहारकः। वरदो वरदाता च वरप्रीतो वरप्रदः। कूटस्थः कूटरूपस्थस्त्रिकूटो मन्त्रविग्रहः मन्त्रार्थो मन्त्रगम्यश्च मन्त्रांशो मन्त्रभागकः। सिद्धिमन्त्रः सिद्धिदाता जपसिद्धिस्वभागकः नामातीतो नामरूपो नामरूपो गुणाश्रयः। गुणकर्ता गुणत्राता गुणातीतो गुणारिहः गुणग्रामो गुणाधीशो गुणनिर्गुणकारकः। आकारमातृरूपस्थो आकारातीतभावनः परमैश्वर्यदाता च परमप्रीतिदायकः। परमः परमानन्द परानन्द परात्परः वैकुण्ठपीठपीठस्थो वैकुण्ठो विष्णुविग्रहः। कैलासवासी कैलासः शिवरूपी शिवाप्रियः जटाजूटो भूषिताङ्गो भस्मधूसरभूषणः। दिग्विलासो दिग्विलाभो दिगन्तर निवासकः ध्यानकर्ता ध्यानमूर्तिर्धारणाधारणप्रियः। तत्त्वस्थः तत्त्वरूपस्थः तत्त्वातीतोऽतितत्त्ववित् तत्त्वसाम्यः तत्त्वगम्यः तत्त्वार्थस्तत्त्वदर्शकः। तत्त्वासनस्तत्त्वमार्गस्तत्त्वान्तस्तत्त्वविग्रहः तत्त्वेश्वरस्तत्त्वनाथ तत्त्वदस्तत्त्वकारणः। दर्शनातीतगो दृश्यो दृश्योऽतीतोऽतिदर्शकः दर्शनो दर्शनातीतो भावनाकाररूपकृत्। मणिपर्वतसंस्थानो मणिभूषणभूषणः मणिप्रीतो मणिश्रेष्ठो मणिस्थो मणिरूपकः। चिन्तामणिगृहान्तस्थ चिन्तामणिविवर्जितः चिन्तक्रान्तो भक्तचिन्तश्चिन्तनाकारचिन्तकः। अचिन्त्यश्चिन्तरूपश्च निश्चिन्तो निश्चयात्मकः निश्चयो निश्चयाधीशो निश्चयात्मकदर्शकः। त्रिविक्रमस्त्रिकालज्ञस्त्रिधामा त्रिपुरान्तकः ब्रह्मचारी व्रतप्रीतो गृहस्थो गृहवासकः। परब्रह्म परन्धाम परमात्मा परात्परः सर्वेश्वरः सर्वमयः सर्वसाक्षी विलक्षणः। मणिद्वीपो द्वीपनाथो द्वीपान्तो द्वीपलक्षणः सप्तसागरकर्ता च सप्तसागरनायकः। महीधरो महीभर्ता महीपालो महीस्वकः महीव्याप्तो व्यक्तरूपः सुव्यक्तो व्यक्तभावनः। सुवेशाढ्यः सुखप्रीतः सुगमो सुगमाश्रयः नारसिंहो वीरसिंहो वीरजोरजनायकः। तापत्रयाग्निसन्तप्तो मध्याह्लादनचन्द्रमः तरुणसापसाराध्यस्तनमध्ये तपोपहः। पररूपः परध्येयः परदैवतदैवतः ब्रह्मपूज्यो जगत्पूज्यो भक्तपूज्यो वरप्रदः। अश्विनिश्चाश्वकर्तारो भरणी भरणोत्सवः। कृत्तिका कृत्यरूपश्च रोहिणी बीजरोहकः। मृगशीर्ष मृगस्वामी आर्द्रा च आर्द्रकचित्तकः। पुनर्वसु वसुप्रीतः पुष्य पुष्यार्क उत्तमः। अश्लेषाश्लेषनाशश्च मघा माधवगर्जकः। पूर्वा पूर्व परं दैवमुत्तरा चोत्तरोत्तरः। हस्तो हस्तक्रियाशक्तिश्चित्रा चित्रविचित्रगः। स्वास्ति स्वस्थ मनश्चैव विशाखा विषहारकः। अनुराधा राधिकेशो ज्येष्ठा ज्येष्ठ प्रियोत्तमः। मूलकन्द जगच्छ्रेष्ठ पूर्वाषाढधनाश्रयः। उत्तराषाढा उद्योगो श्रवणः श्रवणप्रियः। धनिष्ठा धनरूपश्च शततारकतारकः। पूर्वा भाद्रपदा भद्रो उत्तरा भद्रदायकः। रेवतीरवलेशश्च सपिण्डाक्षरविग्रहः। अद्वैतद्वैतचित्तस्थो द्वैताद्वैतविवर्जितः। अभेद्य सर्वभेदश्च भेदाभेदकबोधकः। लाक्षारससुवर्णाभो लक्ष्मणो लक्ष्मणाग्रजः। अयोध्यावासकर्ता च रामरूपनृपोत्तमः। धनुर्धरो धनुर्वेद्यो धनुर्भङ्गो धनुर्जितः। नृपरूपो नराधीशः प्लवङ्गमप्रियोत्तमः। यागरक्षणकर्ता च हयमेधहविर्हविः। रावणान्तकरामश्च विभीषणवरप्रदः। दैत्यसंहारकर्ता च तद्यवतारपरो हरिः। सीतावरणकर्ता च सीताप्राणप्रियोत्तमः। संविदेशः संविदात्मा संविज्ञानप्रदायकः। संवित्कर्ता च भक्तश्च संविदानन्दरूपवान्। संशयातीतः सर्वार्थः सर्वसंशयहारकः। निःसंशय मनोधेयः संशयात्मातिदूरगः। शिवमन्त्रः शिवप्रीतो दीक्षाशैवस्य भावकः। भूपशिक्षाकृतो भूतो भूपभूपत्वदायकः। सर्वधर्मसमायुक्तः सर्वधर्मविवर्धकः। धर्मार्थकाममोक्षस्थश्चातुवर्गफलप्रदः। इच्छाज्ञानक्रियाकर्ता इच्छाज्ञानस्य साधकः। इच्छामय इच्छितश्रीर् इच्छतार्थनिश्चयः। रविवंशकुलोत्पन्नः सर्ववंशाधिकारणः। सर्वशास्ता सर्ववेत्ता सर्वभोक्ता स्वतृप्तिवान्। भक्तभावावतारश्च भुक्तिमुक्तिप्रदायकः। भक्तसिद्धार्थसिद्धश्च सिद्धिबुद्धिप्रदायकः। वाराणसी वासदाता वाराणसी वरप्रदः। वाराणसी नाथरूपो गङ्गामस्तकधारणः। यमुनाप्रिय चित्तश्च यमुनातीरवासकः। गङ्गाधरो गौरीपतिर्गजचर्वविभूषणः। पार्वतीशो पर्वतीशो पर्वतो पर्वतालयः पर्वताश्रमकर्ता च लिङ्गपर्वतत्र्यम्बकः। द्वादश ज्योतिर्लिङ्गश्च सर्वलिङ्गस्वरूपवान् लिङ्गदेहो लिङ्गकर्ता लिङ्गपूज्योतिदुर्लभः। रुद्रप्रियो रुद्रसेव्यो रुद्ररूपो विराटकृत् माला रुद्राक्षभूषाङ्गो जप रुद्राक्षतोषकः। सत्यसन्ध सत्यदाता सत्यकर्ता सदाश्रयः सत्यसाक्षी सत्यलक्षी लक्षातीतमनोहरः। जनको जगदाधीशो जननी जनकाश्रयः जगदो जगदाकारो जनारूपो जनाश्रयः। सृष्टिस्थितो सृष्टिरूपो स्थितिरूपो स्थितिप्रदः संहाररूपो कालाग्निः कालसंहारकारकः। पञ्चवक्त्र पञ्चभूतस्त्रिनेत्रस्त्रिपुरारिहा सप्तपातालपादस्थो महदाकाशशीर्षवान्। जातवेदो वामदेवो सद्यो जातः श्रुतिस्मृतिः श्रेष्ठः श्रेष्ठकरो ज्येष्ठो जयिष्ठो जनवर्धनः। नागभूषो नागनाथो नागरूपो नगाधिपः नगो नगप्रियो नाग्यो नगालय नगान्तकः। अमृतो अमृताकारो अमृतामृतरूपकः अमृताकारचित्तस्थो अमृतोद्भवकारणः। अमृताहारनित्यस्थो अमृतद्रवरूपिणः अमृतांशोऽमृताधीशो अमृतप्रीतिवर्धनः। अनिर्देशो अनिर्वाङ्गो अनङ्गो अङ्गसंश्रयः श्रयदः श्रयरूपश्च श्रयातीतफलप्रदः। उत्तमो उत्तमध्येयो ध्येयातीतोऽतिध्येयकृतः ध्रुवसंस्थानदाता च ध्रुवनिश्चयनिश्चयः। निश्चयो निश्चयश्रेष्ठो निश्चयातीतनिश्चयः निश्चिन्तचित्तरहितो चित्तनिश्चयकारकः। सारांशः सारसाक्षी च सारासारनिवारणः विचार्यमानमानस्थो विचारातीतमानसः। धारणातीतभावस्थो धारणान्वयगोचरः गोचरो गोचरातीत अतीव प्रियगोचरः। प्रियप्रियः प्रियस्वार्थी स्वार्थ अर्थ परप्रदः अर्थार्थसाक्षी लक्षांशो लक्षालक्षणविग्रहः। विग्रहो विग्रहातीतो भक्तनाथो जनार्दनः जगदीशो जगत्राता जगन्मय जगद्गुरु। गुरुर्मूर्तिर्स्वयं वेद्यो वेद्यवेदकरूपकः रूपातीतो रूपकर्ता सर्वरूपार्थदायकः। अर्थदो अर्थमान्यश्च अर्थार्थी अर्थदायकः अर्थांशो अर्थकर्ता च अर्थान्तरमनोगतः। मनोगतो मनस्वामिन् मनोबुद्धिपरायणः। बुद्धिप्रदो बुद्धिदाता विशुद्ध जनमानसः। मानसो मानसाकारो मनसातीतमानसः। सर्वमानस सम्पूर्ण पूर्णाश्रय जगद्विभू। विभवो वैभवश्रेष्ठो सर्ववैभवदायकः। चतुष्षष्टिकलासूत्रश्च चतुष्षष्टिकलामयः। पुराणः श्रवणाकारो पुराणपुरुषोत्तमः। पुरातनः पुराख्यात पूर्वजः पूर्वपूर्वगः। मन्त्रतन्त्रार्थ सर्वज्ञः सर्वतन्त्रप्रकाशकः। तन्त्रवेत्ता तन्त्रकर्ता तन्त्रान्तरनिवासकः। स्तन्त्रगम्य स्तन्त्रमान्य स्तन्त्रयन्त्रफलप्रदः। सर्वसिद्धार्थतत्त्वज्ञ स्तन्त्रराज स्वतन्त्रगः। ब्रह्माण्डकोटिकर्ता च ब्रह्माण्डोदरपूरकः। ब्रह्मोपदेशदाता च ब्रह्मज्ञानपरायणः। जन्मकर्ता जन्मदाता जन्मकर्मफलप्रदः। जन्मनाशो जन्मविदो जन्मान्तरनिवासकः। जगद्वन्द्यो जगत्पूजो जङ्गमो जङ्गमाश्रयः। जगदाधारकर्ता च जगदाकारकारणः। नरनारी शरीरस्थो नरनारी स्वभागकः। हेतुभूतो हेतुरूपो हेतुसाधनवर्जितः। सर्वधातु स्वरूपस्थ सर्वधातु विवर्जितः। स्वयंभू शम्भुरूपश्च सर्वसंशयहारकः। सोऽहं भावस्वभावश्च हंसविग्रहनिग्रहः। श्वासविश्वासनिःश्वास केदारोरवलेश्वरः। अष्टाधिकसहस्रं तु नाम साहस्रमुत्तमः। कीर्तयन्ति सदा तेषां निश्चितार्थफलं लभेत्। एककालं द्विकालं वा त्रिकालं नित्यमेव च। शस्त्रवस्तस्य नश्यन्ति क्षमारूपो भविष्यति। नित्यं सङ्कीर्तनासक्तः कीर्तयेत् पुण्यवासरे। सङ्क्रान्तौ विषुवे चैव पूर्णिमायां विशेषतः। अमायां रविवारे सप्तत्रिवारपाठकः। स्वप्ने दर्शनमाप्नोति कार्यमार्गोऽपि दृश्यते। रविवारे दशावृत्त्या रोगनाशो भविष्यति। सर्वदा सर्वकार्यार्थी जपः सिद्ध्यन्ति सर्वदा। धनार्थी धनमाप्नोति यशार्थी यशमाप्नुयात्। विद्यार्थी लभेत विद्यां ज्ञानार्थी ज्ञानमाप्नुयात्। पुत्रार्थी लभते पुत्रं मोक्षार्थी मोक्षमाप्नुयात्। निष्कामं कीर्तये नित्यं ब्रह्मज्ञानमयो भवेत्। बिल्वैर्वा तुलसीपत्रैश्चम्पकैर्वकुलादिभिः कल्हारैर्जातिकुसुमैरम्बुजैर्वा तुलाक्षतैः। एभिर्नाम सहस्रैतु अर्चयेत् भक्तिमान् नरः। कुलं तारयते तेषां सप्तकोटिशतैरपि। 36 दिनपर्यन्तं तिरावृत्त्या पठेन्नरः। एकचित्तो अर्थयुक्तो तस्य वाक्सिद्धिनिश्चयः। द्विमासं च त्रिमासं च षण्मासं एकभक्तितः आयुः कीर्तिश्च ऐश्वर्यं प्राप्नोत्येव न संशयः। भूपो भूपत्वमाप्नोति वैश्यो धनपतिर्भवेत्। सस्यानि बहुशूद्रस्य निश्चितार्थेन सिद्ध्यति। एवं पठति यो वर्णः सिद्धिर्भवति नान्यथा। प्रातः स्नात्वा विधानेन नित्यकर्म समाप्य च। सम्यक् पूजा विधि कुर्याणां पाठं तदन्तरम्। पूजा कर्तुमशक्तोऽपि पूजा फलमवाप्नुयात्। इति श्री ब्रह्माण्ड पुराणे जमदग्नियोगसंवादे केदारसहस्रनामस्तोत्रं सम्पूर्णम्। श्रीनाथचरणार्पणमस्तु। शुभं भवतु, शुभं भवतु, शुभं भवतु।